सहस्रशीरकामुरुकः सहस्राक्षः सहस्रपात सभूमिपुं सर्वतस्तद्वात्यकिष्टदशाम्बुलम् कुरु भक्तेवे लग्नुं सर्वं जद्भूतं जत्तभाव्यम् उतामृतत्वस्येषानो ददन्नेनातिरोहति एतावानस्य महिमातो ध्यायाश्च पूरुकः पादोऽस्य विश्वाभूतानि त्रिपादस्याव्यतन्दिवि त्रिपादूर्ध्व उदयत्पुरुकः पादोऽस्येहा भवत्पुनः ततो विकुवन् व्यग्रामशासनानशनेत्तभि ततो विराडजायतभिराजोऽपदिपूरुकः स जातोऽत्यर्च्य तपश्चाद्भूमिमथो पुरः तस्माद्गणात् सर्वहूतः संवृतं मृतराज्यम् पशुंस्तांश्चकरे वायव्याणारण्याग्राम्याश्च तस्माद्यग्नात् सर्वहूत रेचाः सामानि जगनीर छन्दांसि जगनीर तस्माद्यजुस्तस्मादजायत तस्मादस्मा अजायन्त जेके चोभयादतः गावोह जगनीरे तस्मात् तस्माज्जाता अजावयः तञ्जगनम् वरहि प्रोक्षन् गुरुकञ्जातमग्रतः तेन देवा अयजन्त साध्या ऋकयश्च सद्गुरुकम् व्यदधुः प्रतिधा व्यकल्पयन् मुखम् किमस्यासीतिम् बाहू किमूरुपादा उच्येत् ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरूतस्य चद्वैष्यः पद्व्याकुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोताद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षपुंशीष्णोऽग्न्यौः समवर्तत पद्भ्याम् भूमिर्दिशः श्रोता तथा लोकाम् अकल्पयन् जयपुरुकेण हविखादेव जगन्मदन्वत वसन्तोऽस्यासीराज्यम् ग्रीम इद्मः शरद्रविः सप्तास्यासन् परिधयस्त्रीः सप्त समिधः कृताः देवा जयनन्दन्वाना अवदनन् पुरुकम् पशुम् जगनेन जगन्मयजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानः स चन्द्रचतुर पूर्वे साध्याः सन्ति देवाः पद्यः संवृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाभिदधूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतम् गुरुकम् महान्तमानित्यवर्णन्तमसः परतात अमेव विद्वादिर्द्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिष्ठरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिम् परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आतपति जो देवानाम् पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तो देवा अग्रे तदब्रुवन् तस्मैवम् ब्राह्मणो विद्या तस्य देवा असन्वशे श्रीशते लक्ष्मीश्च पत्न्या बहोराद्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातम् विश्वन्निकाणामुम् इकाण सर्वलोकम् इकाण